इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। देशः कोविड संक्रमणेन स्वस्थता दिशि दृढतया अग्रेसरति। एतदन्तराले स्वस्थतामानं संवर्ध्य 84.92% अंकितम्। भारतीय औषध महानियन्त्रकेण अधिदेशं कोविड सूच्यौषधस्य उपलब्धता संवर्धनाय कोविड सूच्यौषधस्य समूहानां परीक्षणस्य नियमेषु शैथिल्यं प्रदत्तम्। केन्द्रीय मन्त्री धर्मेन्द्र प्रधानः उक्तवान् यत् भारतदेशः सूच्यौषध विनिर्माण क्षेत्रे उत्पादन क्षमतायाः परिवर्धने निरन्तरं कार्यं करोति। अपि च क्रीडावार्तासु, भारतीय क्रिकेट दलं ह्यः इंग्लैण्ड देशं प्रति प्रस्थानम् अकरोत्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तः अपि यथायोग्यं सूच्यौषधं स्वीकृत्य अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनाशिकावरकं धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। समस्तेऽपि देशे कोविड संक्रमणस्य सक्रिय नवीन प्रकरणानां संख्या निरन्तरम् अपचीयमाना दृश्यते। अजस्रम् एकविंशे दिनेऽपि नवीनानां प्रकरणानां तुलनायां स्वस्थीभूयमानानां रोगिणां संख्या समधिका वर्तते। अनेन साकमेव स्वस्थीभूयमानानां संख्या प्रतिशत 0.48 संजातास्ति। स्वास्थ्य मन्त्रालयेन उक्तं यत् सकारात्मिका परिमिति प्रतिशतं 0.36 वर्तते। केन्द्रीय मन्त्री धर्मेन्द्र प्रधान उक्तवान् यत् भारतदेश सूच्यौषध विनिर्माण क्षेत्रे उत्पादन क्षमताया परिवर्धने निरन्तरं कार्यं करोति। इण्डियन ऑयल कॉर्पोरेशन लिमिटेड अपि च अपोलो चिकित्सालय द्वारा संयुक्त रूपेण भुवनेश्वरे आयोजिते 7-दिवसीय टीकाकरणाभियानस्य शुभारम्भं कुर्वन् ह्यः उक्तवान् यत् जुलाई मासं यावत् भारते सूच्यौषधोत्पादनस्य क्षमता 1 कोटिमिता भविष्यति। भारतीय औषध महानियन्त्रकेण अधिदेशं कोविड सूच्यौषधस्य उपलब्धता संवर्धनाय सूच्यौषधस्य आयाताय अनुमतिः, प्राप्तेः अनन्तरं पूरक परीक्षणस्य आयातीकृत कोविड सूच्यौषधस्य समूहानां च परीक्षणस्य नियमेषु शैथिल्यं प्रदत्तम्। केन्द्रीय औषधि नियामक विभागेन उक्तं यत् वैक्सीन इति सूच्यौषधस्य त्वरितं निर्वाधञ्च आयातीकरणाय पूर्वतोऽधिकार शिथिलता प्रदत्ता वर्तते। यद्यपि भारतीय औषधि महानियन्त्रकेण उक्तं यत् सूच्यौषध समूहस्य विश्लेषणाय प्रमाणपत्रस्य अन्वेषणं समीक्षा च अधुनापि कसौलीस्थितेन केन्द्रीय अन्वीक्षण प्रयोगशाला द्वारा एव विधास्यते। केन्द्रीय माध्यमिक परीक्षा संघस्य परीक्षा विषयिक संशयेष् विरामो जातः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां भौमवासरे समायोजिते उपवेशने महदयं निर्णयो नीतः यत् एताः 12 कक्षायाः परीक्षाः निरस्तीकृताः इति। उपवेशनेऽस्मिन् प्रधानमन्त्रिणा उक्तं यत् बालानां सुरक्षा स्वास्थ्यं च सर्वोपरि अस्ति। एतादृशे काले छात्रान् मानसिक सन्तापे पातनं समीचीनं नास्ति। उपवेशनेऽस्मिन् प्रधानमन्त्रिणा परीक्षा संघस्य अधिकारिणः निर्दिष्टाः यत् ते छात्राणां परीक्षा परिणामाः परिशोधित मानदण्डानुसारि सुसमये च निर्मापयन्तु इति। तेन अस्य निर्णयस्य आधारः छात्रहितैषिता एव अस्ति इत्यपि उक्तम्। शिक्षक अभिभावकादिभिः छात्रेषु संवेदनशीलतायाः व्यवहारः करणीयः इत्यपि श्रीमता मोदिना उक्तम्। प्रधानमन्त्रिणा अग्रेऽपि उक्तं यत् राष्ट्रे महामार्याः स्थितिः सम्प्रत्यपि वर्तमाना अस्ति, भवतु नाम संख्याः अपचीयमानाः स्युः। नवनियुक्तः राष्ट्रिय मानवाधिकार आयोगस्य अध्यक्षः सर्वोच्च न्यायालयस्य सेवानिवृत्त न्यायाधीशेन अरुणकुमार मिश्रवर्येण ह्यः नवदिल्ल्यां राष्ट्रिय मानवाधिकार आयोगस्य अध्यक्षपदं स्वीकृतम्। अन्ते च क्रीडावार्तासु, भारतीय क्रिकेट दलं ह्यः इंग्लैण्ड देशं प्रति प्रस्थानम् अकरोत्। ब्रिटेन देशस्य प्रशासनेन इंग्लैण्ड यात्रारतानां भारतीय पुरुष दलस्य महिला दलस्य च क्रीडक क्रीडिकानां परिवारजनाः सहयोगिनञ्च क्रीडकैः साकम् एव गन्तुमपि अनुमताः सन्ति। दलनायकस्य विराट कोहलिनः नेतृत्वे भारतीय दलं इंग्लैण्ड देशे 6 क्रिकेट निकषस्पर्धाः खेलिष्यति। भारतीय क्रिकेट दलं जून 18 साउथहैम्पटन मध्ये आईसीसी विश्वकप निकष विजेतृस्पर्धायाः नायकद्वन्द्वे अपि न्यूजीलैण्ड दलेन साकं योत्स्यति इति वार्ताः।